नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रत्नावली नाटिकायाः षोडश भागस्य इत्युक्ते अंतिम भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तो विषयारम्भं करिष्यामः। अंकस्य किं लक्षणं? प्रत्यक्ष नेतृचरितो रसभाव समुज्ज्वलाः भवेद्दगूढ़ शब्दार्थाः क्षुद्रचूर्णक संयुताः आवश्यकानां कार्याणाम् अविरोधाद् विनिर्मिताः अंतनिष्क्रान्तरखिला पात्रोऽङ्काः इति कीर्तिताः। सूत्रधारस्य किं लक्षणं? नाट्योपकरणादीनि सूत्रमित्यभिधीयते। सूत्रं धारयते यस्तु सूत्रधारः स उच्यते। प्रस्तावनायाः किं लक्षणं? नटी विदूषको वापि पारिपार्श्विक एव वा सूत्रधारेण संहिता संलाप यत्र कुर्वते चित्रैर्वाक्यैः स्वकार्योक्तैः प्रस्तुताख्यपि भीर्मथैः आमुखं तत्त्वविज्ञेयं नाम्ना प्रस्तावनापिशा। विस्कम्भस्य किं लक्षणं? वृत्तवर्तिष्यमाणानां कथांसानां निदर्शकाः संक्षिप्तार्थस्तु विस्कम्भाः आदाबंक च दर्शिताः। प्रवेशकस्य किं लक्षणं? प्रवेशकोनुदातोक्त्या नीचपात्र प्रयोजिताः अंकद्वयान्तर्विज्ञेयाः शेषं विस्कम्भके यथा। नेपथ्यस्य किं लक्षणं? रामादि व्यंजको वेशो नटे नेपथ्यमुच्यते। स्वगतस्य किं लक्षणं? अश्रव्यं खलु यद्वस्तु तदीह स्वगतं मतम्। प्रकाशस्य किं लक्षणं? सर्वश्राव्यं प्रकाशं स्यात्। जनान्तिकस्य किं लक्षणं? अन्योन्यमन्त्रणं यस्यात् जनान्त तज्जनान्तिकम्। आकाशभासितस्य किं लक्षणं? किं ब्रवीषीति यन्नाट्ये विना पात्रं प्रयुज्यते। श्रुत्वेवानोक्तमप्यर्थैः तत् स्यादाकाशभाषितम्। नायकस्य किं लक्षणं? त्यागी कृति कुलीनश्च सुश्रीको रूप यौवनोत्साही दक्षोऽनुरक्तलोकस्तेजो वैदग्ध्य शीलवान् नेता। नायिकायाः किं लक्षणं? नवानुरागकन्यात्र नायिका नृपवंशजा संप्रवर्तेत नेतास्थां देव्याश्नासेन शंकिता। देवी पुनर्भवेज्येष्ठा प्रगल्भानुपवंशजा पदे पदे मानवती। तद्वंशाः संगमोद्वयोः। विदूषकस्य किं लक्षणं? कुसुमवसन्त्याद्यभिधाः कर्म वपुर्वेशाढ्यैः। हास्यकाराः कलह रीति विदूषकाः स्यात् कर्मज्ञाः। कंचुक्याः किं लक्षणं? अंतःपुरवासी षण्ढो वृद्धो धार्मिको ब्राह्मणः। अंतःपुरचरो वृद्धो विप्रगुण गणान्विताः। सर्वकार्यार्थकुशलाः
कंचुकित्यभिधीयते। संगीतकस्य किं लक्षणं? नृत्यगीतादिकं वाद्यं त्रयं संगीतमुच्यते। चर्चरिध्वनेः किं लक्षणं? हस्ततालयुतः शब्द चर्चरिध्वनिरुच्यते। प्ररोचना का उन्मुखीकरणं तत्र प्रशंसातः प्ररोचना। अपवार्यस्य किं लक्षणं? तद्भवेदपवारीतं रहस्यं तु यदन्यस्य परावृत्य प्रकाशते। कथोद्घातस्य किं लक्षणं? सूत्रधारस्य वाक्यं वा समादायार्थमस्य वा भवेत् पात्र प्रवेशश्चेत् कथोद्घातः सौच्यते। पताकास्थानकस्य किं लक्षणं? यत्रार्थे चिन्तितेऽन्यस्मिन् स्तल्लिङ्गोऽन्य प्रयुज्यते। आगन्तुकेन भावेन पताकास्थानकं तु तत्। बीजस्य किं लक्षणं? अल्पमात्रं समुद्दिष्टं बहुधा यद् विसर्पति। फलस्य प्रथमो हेतुर्बीजमित्यभिधीयते। आसीः किं लक्षणं? आसीरभीष्टजनाशंसा एतदेव भरतवाक्यं भवति। रत्नावली इत्यस्याः अर्थः कः? रत्नानां मुक्तानां आवली समूहः। रत्नावली नाम रत्नमाला इत्यर्थः। पक्षे नायिका अपि भवति। भरतवाक्यं कुत्र करणीयं? नाटकस्य समाप्तौ अथवा नाटिकायाः समाप्तौ। रत्नावली इत्यत्र कः समासः? रत्नानाम् आवली रत्नावली षष्ठी तत्पुरुष समासः। रत्नानाम् आवली यत्र सा रत्नावली बहुव्रीहि समासश्च। किमर्थं कविः श्रीहर्षः ग्रन्थस्यास्य नाम रत्नावली इति अकरोत्? ग्रन्थेऽस्मिन् नायिकायाः रत्नावल्याः भूमिका महती वर्तते। अपि च सर्वेषां पात्राणाम् अपेक्षया रत्नावली पात्रस्य योगदानं सर्वेभ्यः अतिशेते। पुनश्च इयं तु ग्रन्थस्यास्य मुख्या नायिका भवति। यदि रत्नावली नाटिकायां रत्नावली न अभविष्यत् तर्हि नाटिकायाः सौन्दर्यस्य हानिः स्यात्। सर्वपात्रापेक्षया इयम् अतीव सुन्दरी आसीत्। शान्तस्वभावा भवति। कदापि विपदि अपि धैर्यं न नाशयति। बहुकष्टम् आसाद्यपि कदापि स्वमुखं नोद्घाटयति। परिस्थित्यनुकूलं कार्यं साधयति। सम्भ्रान्तवंशोत्पन्ना भूत्वापि सति कदापि मनसि गर्वभावं नैव आनीतवती। अपितु राज्ञ्याः अन्तःपुरे दासीवदेव तिष्ठति। योगन्धरायणस्य वचनं कदापि न प्रकटयति। एकपतिव्रता भवति। एतत् सर्वं विचिन्त्य श्रीहर्षः ग्रन्थस्यास्य नाम नायिकायाः रत्नावल्याः नाम्न्या कारितवान्। अद्य एतावत्पर्यन्तं
रत्नावली नाटिकायाः प्रश्नोत्तर विषयः वयम् आलोचनां कृतवन्तः। श्वः शिशुपालवधस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।